ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगोऽञ्च संशसि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सनिश्चितं। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगो पृथक् बाला प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फला। यः साङ्ख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्नोति रेव यः योगयुक्तो मुनिः ब्रह्मन् चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा जितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो हन्मेत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रान् अश्वान् गच्छन् स्वपश्वसन् परपन्निसृजन् गृह्णन् उन्मिषन् निनिशन्नपि इन्द्रियार्थेषु वर्तन्त इति धारयन्। ब्रह्मण्या ब्रह्मकर्माणि सङ्गत्वात्मशुद्धये लिप्यते न स पापेन पद्मपत्रमिमम्भसा। कायेन मनसा बुद्ध्या कैर्वलिन्द्रियैरपि योगिनः पर्व कुर्वन्ते सङ्गत्वात्मशुद्धये। युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकम्। अयुक्तकामकार्येण फले सक्तो निवर्तते। सर्वकर्माणि मनसा सम्यस्यात्मे सुखं वशी नवद्वारे पुण्ये देहि नैव कुर्वन्न कार्यं न कृत्वा न कर्माणि लोकस्य श्रूयति प्रभु। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं नैव चैव सुकृतं विभु अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः तान् येन तु तदज्ञान येषां नाशितमात्मनः येषामधिकवचनाय प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानं तन्निष्ठास्तत्परायणः गच्छन्तः पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। विद्याविनयसम्पन्ने ब्राह्मणे कविहस्तिनां शुनि चैवाश्वपाके च पंडिता समदर्शना। इहैव त्यजितः सर्वो येषां माने स्थितं मनः निर्दोषो हि समः ब्रह्म तस्मात् ब्रह्मणि ते स्थितः। बाह्यस्पर्शे न प्ररुष्ये प्रियं प्राप्य न द्विजे प्राप्य च प्रियं। स्थिरबुद्धिर्स्थिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थिते। बाह्यस्पर्शे प्रियं प्राप्य बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखम्। स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते। ये हि संस्पर्शजं भोगं दुःखमाप्नोति रेव यः स योगी अत्यन्तवन्तः कौन्तेय न तेषु रमते बुधः। शक्नोति हैव यः सोढुं प्राक्शरीर विमोक्षणः कामक्रोधो वियुक्तानां कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तराराम तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति। लभन्ते ब्रह्मनिर्वाणं क्षीणकल्मषः छिन्नद्वैतायतात्मानं सर्वभूतहिते रतः। कामक्रोधो युक्तानां यतीनायत चेतसः
अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शं बुद्ध्वा बहिर्बाह्यश्चक्षुश्चैव तरे बृहो प्राणार्पणः समोयुत्वा नासाभ्यन्तरचारिणो यतेन्द्रियो मनो भूत्वा मुनिर्मोक्ष्य परायणः कर्तेच्छाभयो क्रोध यः सदा मुक्त एव सः भोक्तारयज्ञतपसा सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोग कर्म संन्यासयोगो नाम पञ्चमोऽध्यायः।